श्रीः श्रीमते रामानुजाय नमः श्रीदेविमहात्म्यं वदुर्गासप्तसती अथ कीलकस्तोत्रं जय जय देवी जय जय देवी, देवी दुर्गादेवी चरणं कनकदुर्गादेवी चरणम् ट्वेल्थ श्लोक सुभाग्यादी चिंजित ललना जने तत् तत जब्यम शुभ शनिस्तु जब्यमस्त्रे संबत् तिरुच्चकैः भवत्येव समग्राभि तदप्रारभ्यमेवदत् दत ऐश्वर्यं दत्प्रसादेन सौभाग्यारोग्यमेव च शत्रुघानि परो मोक्षः स्तूय किं जनैः चण्डिकां कृतये नाभि यस्मरे सदतं नरः हृत्यं काममवाप्नोति हृदि देवि सदा वसेत् अक्रदोमं महादेवाकृतं कीलकवारणं निष्कीलञ्ज तदाकृत्वा पठितव्यं समाहितैः इति श्रीभगवद्या कीलकस्तोत्रं समाप्तम् अत देवी कवशम् अस्य श्रीचण्डिकव सस्य ब्रह्मा ऋषिः अनुष्टुप् चामुण्डा देवता अङ्गन्या सोक्तमातरो बीजं तिक्पन्ददेवदत्वं श्रीजगदम्ब प्रीत्यर्थे जबे विनियोगगा ॐ चण्डिकायै मार्कण्डेय उवाच ॐ यद्गुव्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कस्यचिदाख्यातं तन्मे भृगि पितामहः ब्रह्मोवाच अस्ति गुव्यदमं विप्रसर्वभूतोपकारगम् देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने प्रथमं शैलबुत्री तिवितीयं ब्रह्मचारिणी तृतीयं चन्द्रकण्डेति कूष्माण्डेति च दुर्दकं पञ्चमं स्कन्दमादेदि षष्ठं गात्यायिनी तथा सप्तमं कालरात्रिश्च मगागौरीदि साष्टमम् नवमं सिद्धिदात्री, च नवदुर्गा प्रकीर्तिताघा क्तान्येतानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानास्तु शत्रुमद्यगदारणे विषमे दुर्गमे चैव भयाता शरणं गताः न तेषां जायते किञ्जितशुभमृणसङ्कटे आभतं न च पस्यन्ति सोगदुग्गभयङ्करीं यैस्तु भक्त्या स्मृता नित्यं तेषां वृद्धिप्रजायते हि त्वां स्मरन्ति देवेशी रक्षसितान्नशंसय प्रेदसंस्थातु चामुण्डा परागी महिषासना ऐन्द्री गज समारूढा वैष्णवी गरुडासना नारसिंही महावीर्या शिवदूतिमहापला माहेश्वरी वृषारूढा कौमारीसि किवाहना लक्ष्मी पद्मासना देवी बद्महस्ता हरिप्रिया श्वेतरूपतरा देवी ईश्वरी वृषवाहना ब्राह्मी समारूढा सर्वा भरणभूषिता सर्वयोगसमन्वितान् रामानुजदासन् लोकाः लोका सुखिनो भवन्तु सर्वे जना सुखिनो भवन्तु